നമസ്തേ നാരായണീയം ദശകം കാളിയ കാളിന്ദിപ്രാപ്തിയും ഗോകുലങ്ങൾക്ക് വിഷബാധയും സൗബരിർ നാമപൂർവം कालिन्द्यन्धर्द्वादशाभ्रम् तपस्यन् मीनौव्रादे स्नेहवान् भोगलोले तार्क्ष्यम् साक्षात् पैष्यदाघ्रे कदाचित् त्व हन्तम् सच्युदम् हृच्च सूनुम् मीनम् कञ्चिच्चदम् सः तत्तच्चित्ते शप्तवानत्र जन्तून् भोक्ता जीवितम् चापि मोक्ता तस्मिन्काले दर्पाद। सर्पारादे कल्पितम् भागमस्नन् तेन क्रोधात् तत्फदाम् भोजबाजा पक्षिप्तः तद्दुरापम्पयोगात् गोरे तस्मिन् सूरजा नीरवासे ीरे वृक्षाः विच्छदा श्वेलवेगाद् पक्ष्युव्रादाः पेदुरब्रेपदन्दः कारुण्यार्द्रम् त्वन्मनस्तेन जातम् काले तस्मिन् एकदा सीरपाणिम् मुक्ता यादे यामुनम् काननान्दम् त्वय्युद्धामग्रीष्म भीष्मोष्म गो गोपालाः व्यापितन्श्वेलतोऽयम् न स्यज्जीवान् विच्युदाश्मातलेतान् विश्वान् पश्यन् अच्युतत्वम् दयार्द्रः प्राप्योपान्दम् जीवयामासीद्राक् श्रीखडाक्षैः किम् किम् जातो हर्षवेद्वर्षादिरेकः सर्वाङ्गेष्विुत्थिदा गोपसङ्गाः दृष्टाग्रे त्वम् त्वत्कृदम् तद्विदन्तः त्वामालिङ्गम् दृष्टनानाप्रभावाः गावच्चैवम् लब्धजीवाशनेन स्वीदानन्दा त्वाम् च दृष्ट्वा पुरस्तात् ्रागावव्रु सर्वदो हर्षबाष्पम् व्यामुञ्जन्द्यो मन्द मुद्ध्यन्निनादाः रोमाञ्जोऽयम् सर्वदो न शरीरे भूयस्यन्दः काचिदानन्दमूर्चा आचर्योऽयम् श्वेलवेगो मुगुन्देदी उक्तो गोबैः नन्दिदो वन्दिदो भूः एवम् भक्तान् मुक्तजीवानभि त्वम् मुग्धा पाङ्गैः अस्तरोगांस्तनोषि तातृम्भूद स्वीदकारुण्यभूमा रोगात्पाया पाया वायुगेहादिवास गोविन्दनाम सङ्गीर्तनम् गोविन्दा गोविन्द गुरु भगवन्नमस्ते हरे कृष्ण कुर्वायुरप्पा नारायण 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 लोका सुखिनो भवता सुखिनो लोका समस्ता सुखिनो भवन् कृष्ण गुरुवारप्प